नमस्कारः। ई स्नातकोत्तर पाठ्यक्रमस्य अस्याम् ई पाठशालायां भवतां समेषां ज्योतिर्विदुषां हार्दं स्वागतम् अहं करोमि। अद्यतनीय कक्षायाः यः खलु पाठः निर्धारितः वर्तते तस्य विवरणम् इदानीं मया प्रस्तूयते। अत्र विषयनाम ज्योतिषगणितम्। अस्य ज्योतिषगणितस्य षष्ठपत्रस्य सूर्यसिद्धान्तः उत्तरार्धम् इत्यस्य द्वितीयोऽयं पाठः वर्तते अद्य, यस्य नाम ग्रहणसम्भावना इत्यस्ति। भो छात्रा, मित्राणि च, यथा वयं सर्वे जानीमः यत् कस्यापि पाठस्य रचनायां मूले कानिचन उद्देश्यानि भवन्त्येव। यानि उद्देश्यानि आधारीकृत्यैव तस्य पाठस्याध्ययनं वयं कुर्मः। तर्हि तावत् अस्य पाठस्य रचनायां मूले कानि उद्देश्यानि सन्ति तान्यत्र मया उपस्थाप्यन्ते। तत्र सर्वप्रथमम् अस्य पाठस्याध्ययनेन छात्राः ग्रहणं कदा सम्भवति इति ज्ञास्यन्ति, अर्थात् कदा ग्रहणं जायते, एवं च ग्रहणकालिकरविचन्द्रयोः साधनं कर्तुं शक्ष्यन्ति, अर्थात् ग्रहणकालिकरवेः ग्रहणकालिकचन्द्रस्य च साधनं कथं कर्तव्यम् इत्यस्मिन् विषये छात्राः दक्षाः भविष्यन्ति। अपि च ग्रहणकालिकग्राह्यग्राहकयोः निर्णयमपि कर्तुं छात्राः प्रवीणाः भविष्यन्ति, अर्थात् सूर्यग्रहणे कः ग्राहकः कश्च ग्राह्यः वर्तते, एवमेव चन्द्रग्रहणेऽपि ग्राह्यग्राहकयोः निर्णये छात्राः प्रवीणाः भविष्यन्ति। एतदतिरिक्तं च ग्रहणसम्भवक्षेत्रस्य परिचयज्ञानेऽपि छात्राः निपुणाः भविष्यन्ति, अर्थात् ग्रहणसम्भवक्षेत्रस्य कथं निर्माणं कर्तव्यम् इत्यस्मिन् विषये छात्राः प्रवीणाः भविष्यन्ति। भो छात्रा, अस्मिन् ज्योतिषशास्त्रे ग्रहणकथनावसरे ग्रहणसम्भावनायाः विशिष्टं चिन्तनं विद्यते, यत् ग्रहणं भविष्यति न वा भविष्यति, यदि भविष्यति तर्हि कदा भविष्यति इत्येतत् विशिष्टं चिन्तनम् अस्मिन् शास्त्रे ग्रहणावसरे कृतं वर्तते। तत्रापि मुख्यत्वेन रविचन्द्रयोः ग्रहणं कदा सम्भवति इति प्रश्नः सदा ग्रहणज्ञाने हेतुत्वेन तिष्ठति, यतोहि सप्त ग्रहेषु रविचन्द्रयोः ग्रहणमेव सर्वाधिकं महत्त्वपूर्णं वर्तते। अतः अनयोः द्वयोः एव मुख्यग्रहयोः ग्रहणं कदा सम्भवति इति प्रश्नः महत्त्वपूर्णः वर्तते। भवद्भिः पूर्वमेव पठितं यत् चन्द्रस्य स्वगततेजसः अभावात् यावती प्रदेशे रविकिरणाः लगन्ति तावानेव भागः समुज्ज्वलः भवति, तद्विपरीतभागश्च तमोमयः अनुज्ज्वलः भवति, यतोहि तत्र रविकिरणाः न पतन्ति। एवं प्रकारेण चन्द्रपरितः प्रसरणशीलाः रविकिरणाः यदा भूभाबिम्बेनावरुद्धाः सन्तः आकाशे अन्धकारमयीं सूचीम् उत्पादयन्ति, यतोहि भूबिम्बः रविबिम्बादल्पतरः वर्तते। एतदर्थमेव अस्याः सूचेः रचना आकाशे जायते। तत्र तावत् ग्रहणसम्भावनायां चन्द्रबिम्बभूभयोः संयोग एव कारणं वर्तते। अत्र भूबिम्बरविबिम्बौ परितः क्रमस्पर्शरेखाः याः स्युः तासां क्रमस्पर्शरेखाणां समान्तरत्वात् नियतं भूबिम्बाभिमुखम् उत्तरोत्तरं सङ्कुचिताकारा आकाशे एकत्र बिन्दौ एव मिलन्ति ताः सर्वाः रेखाः स्पर्शरेखाः। तेन सूच्याकारा जाता इयं भूभा रविबिम्बात् भूबिम्बस्य अल्पत्वात्। इदमेव कारणं तत्र मुख्यत्वेन वर्तते भूभायाः सूच्याकारकत्वे। यथा च भास्करीयं मतं तत्र विद्यते यत् भानुर्बिम्बप्रथुत्वादप्रथु पृथिव्याः प्रभाहि सूच्यग्रा दीर्घतया शशिकक्षामतीत्य दूरं बहिर्याता। तत्र स्वविमण्डले परिभ्रमन् चन्द्रः यदा अस्यां भूभासूच्यां प्रविशति तदा
चंद्रबिंबे रविकिरण संयोगाभावः जायते तथा च रविकिरण संयोगाभावादेव रविकिरणवशाद् चंद्रस्य औज्ज्वल्यात् तदानीं चंद्रबिंबे स्वच्छतायाः अभावः दृश्यते। परंतु एतादृशी स्थितिः तु भूबिंबाद् उभयतः सूर्य भूबिंबयोः गतत्वात् रवितः षड्राश्यन्तरे नाम अशीत्युत्तर एकशदंशान्तरे एव भवति। चन्द्रस्थित्या तु असौ कालः पूर्णान्तकालः इति मन्यते। अत एव सूर्यसिद्धान्तोक्तरीत्या भानोर्भार्धे महिच्छाया इत्यनेन सूर्यतः षड्राश्यन्तरे भूभायाः रविगत्या भ्रमणात् तत्रान्तर्वर्तमानः चन्द्रः रवितः षड्भान्तरितः सिध्यति। अत एव पूर्णान्ते इयं स्थितिः जायते। तत्रापि यस्यां पूर्णिमायां चन्द्रशरः भूभाचन्द्रबिम्बयोः मानयोगार्थात् अल्पः स्यात् तस्यामेव पूर्णिमायां भूभान्तः चन्द्रबिम्बस्य प्रवेशात् भूभया गृहीतचन्द्र इत्यतः ग्रहणस्य सम्भावना जायते, अर्थात् तदा एव ग्रहणः सम्भवति। इदानीं वृत्तचित्रमाध्यमेन अस्य पाठस्य स्वरूपम् अहम् अत्र उपस्थापयामि। तत्र ग्रहणं सर्वप्रथमं, तत्र ग्रहणसम्भावना कथनम्, अर्थात् ग्रहणं कदा सम्भाव्यते, कदा च न सम्भाव्यते, तदनन्तरं च ग्रहणकालिकयोः रविचन्द्रयोः साधनं। यतोहि वस्तुतः मुख्यरूपेण पाठेस्मिन् रविग्रहणस्य चन्द्रग्रहणस्य च चर्चा विद्यते, अतः ग्रहणकालिकयोः रविचन्द्रयोः साधनं तु आवश्यकमेव। यतोहि साधनेन विना तु किमपि न भवितुं शक्यते पाठेस्मिन् ग्रहणचर्चाविषयके। तदनन्तरं च ग्राह्यग्राहकयोः निर्णयः अपि आवश्यकः वर्तते। चन्द्रग्रहणे ग्राह्यग्राहकयोः निर्णयः, एवमेव सूर्यग्रहणे च ग्राह्यग्राहकयोः कीदृशी स्थितिः भवति, तत्र अस्य निर्णयः तु आवश्यकः वर्तते। तत्र तावत् मूलश्लोकः वर्तते सूर्यसिद्धान्ते अस्मिन् यत् भानोर्भार्धे महिच्छाया तत्तुल्येऽर्कसमेऽपि वा शशाङ्कपाते ग्रहणं कियद्भागाधिको न के। तुल्यौ राश्यादिभिः स्याताम् अमावस्यान्तकालिकौ सूर्येन्दुपौर्णमास्यन्ते भार्धे भागादिभिः समौ गतैष्य पर्वनाडीनां स्वफलेनोन संयुतौ समलिप्तौ भवेतां तौ पातस्तात्कालिकोऽन्यथा। अत्र एषु पद्येषु प्रथमपद्ये तावत् ग्रहणसम्भावनाविषये एव सर्वं कथितमस्ति, यत् कदा ग्रहणसम्भावना जायते। तदनन्तरं च द्वितीये श्लोके तावत् सूर्यचन्द्रयोः ग्रहणकालः सूचितः वर्तते, यत् कदा सूर्यग्रहणं जायते, कदा च चन्द्रग्रहणं जायते, अस्य कालः अत्र वर्णितः अस्मिन् श्लोके। तृतीये च श्लोके ग्रहणकालिकयोः रविचन्द्रयोः साधनम् आचार्येण अत्र विस्तरेण आख्यातमस्ति। ग्रहणस्य साधनकाले रविचन्द्रयोः षड्राश्यन्तर्गतत्वात् भूभा भ्रमति इति तु सर्वैः विदितमेव। तत्रैव रविकरवशादुत्पन्ना भूभा कदा ग्रहणं सम्पादयति इति ज्योतिर्विद्भिः विज्ञेयम्। अत्र तावत् श्लोकानाम् एतेषां व्याख्या वर्तते यत् भानोः नाम सूर्यतः भार्धे अर्थात् राशिषट्कान्तरे वा अशीत्युत्तर एकशतांशान्तरे महिच्छाया अर्थात् पृथिव्याः छाया अर्थात् भूभा तत्तुल्ये नाम तया महिच्छायया समे वा सूर्येण समे अर्थात् समे नाम राश्यादिभिः तुल्यमानके अपि कियद्भागाधिकोनके। अत्र कियद्भिः भागैः नाम अंशैः अधिके वा ऊनके अर्थात् अधिके वा अल्पके शशाङ्कपाते नाम चन्द्रस्य पाते सति ग्रहणमिदं सम्भाव्यते। अमावस्यान्तकाले तु सूर्येन्दु सूर्यः चन्द्रश्च द्वावपि सूर्येन्दु राश्यादिभिः सर्वांशतया तुल्यौ स्याताम् इति तु स्पष्टमेव अमान्तकाले। अथ च पौर्णमास्यान्तेऽपि तौ रवीन्दु
भारधे अर्थात षड्राश्यंतरे भागाधिभिः नाम अंशाद्यवयवैः समौ भवतः, अर्थात राश्यादिमाने तु षड्राशीनाम् अंतरं तत्र जायते पूर्णिमान्ते, परंतु अंशाद्यवयवैः सूर्यचंद्रौ तुल्यौ भवतः, अर्थात रविचंद्रयोः राशिषट्कान्तरस्थितत्वात् तयोः फलेन नाम स्वस्वकलादिकेन फलेन ऊनसंयुतौ गतनाडिजनितफलेन रहितौ गम्यनाडिजनितफलेन च सहितौ तौ द्वौ इष्टकालिकौ सूर्येन्दु समकलौ अमान्ते राश्यादिसर्वावयवेन पूर्णिमान्ते च अंशादिमानेन तुल्यौ भवतः। तथा च पातः नाम चन्द्रस्य यः पातः वर्तते क्रांतिमंडल चंद्र विमंडल संपात रूपः, असौ पातः तात्कालिकः अर्थात अभीष्टकालिकः, अन्यथा नाम रविचंद्रयोः फलसंस्कारात् वैपरीत्य रूपेण वैपरीत्य फलसंस्कारेण अर्थात गतचालन फलेन सहितः कर्तव्यः, तथा च ऐश्यचालन फलेन रहितः कर्तव्यः, तदा असौ पर्वांतकालिकः पातः भवति। अत्र एतेषां श्लोकानां कः सरलार्थः तावत् वर्तते तन्मया उपस्थाप्यते। सूर्यतः षड्राश्यन्तरे सर्वदा भूभायाः भ्रमणं भवति, रविगतितुल्या एव भवति अस्यापि गतिः। तया भूभया समे सूर्येण समे वा राश्यादिभिः तुल्यमानके अपि वा कियद्भिः भागांशैः अधिके वा ऊनके चन्द्रपाते सति ग्रहणं सम्भाव्यते, अर्थात् भूभातुल्यो यदा चंद्रपातो भवति तदा ग्रहणं जायते, वा सूर्यतुल्ये चंद्रपातेपि ग्रहणं जायते, अपि च भूभातः वा रवितः कियद्भिरंशैः ऊने अधिकः वा यदा चंद्रपातः भवति तदा तु ग्रहणमिति। अत्र कियद्भागाधिकोनके वाक्येस्मिन् कियत् शब्दः किञ्चित् इत्यर्थं ज्ञापयति। तत्र कस्मिंश्चिदपि प्रमाणके विषये किञ्चित् त्वम् अर्धाल्पत्वे प्रायः प्रयुज्यते, न तु अर्धाधिके। अनेन स्पष्टीभवति यत् अत्र त्रिंशदंशात्मके राशौ अर्धाल्पत्वम् अर्थात् पञ्चदशांश अल्पत्वम् एकादिचतुर्दशान्तं भवितुमर्हति। भास्कराचार्येणापि मनूनकाः स्याद् ग्रहणस्य सम्भवः इत्यवोचत् स्वकीयग्रन्थे सिद्धान्तशिरोमणौ। तथा च आर्यभट्टस्य संख्यावगमकपद्येन कियत् इत्यत्र यः विधिः आर्यभट्टेन प्रतिपादितः वर्तते तदनुसारेण कि इत्यनेन एकं य इत्यनेन च एकम् एतौ द्वौ अपि यथास्थानं स्थापिते एकादश इत्यस्य बोधं कारयन्ति। अर्थात् कियत् शब्दः एकादशसङ्ख्यायाः बोधकः तावत् वर्तते पद्येस्मिन्। तेन भूभा सूर्यान्यतरात् एकादशांश अधिके ऊनके वा चन्द्रपाते ग्रहणस्य सम्भवम् इत्यस्माभिः ज्ञेयम् आर्यभटीयमतानुसारेण। अथ रविचन्द्रग्रहणयोः कालज्ञानविषयेऽपि रविचन्द्रौ राश्यादिभिः सर्वांशतया तुल्यौ भवेताम्। एष कालः अमावस्यान्तकालः भवति। तथा च रविचन्द्रयोः षड्राश्यन्तरिते सति तौ अंशाद्यवयवैः समौ भवतः, एष कालः पौर्णमास्यान्तकालः भवति। अर्थात् यदा रविचन्द्रयोः स्थानयोः अन्तरं राशिषट्कं भवति, अर्थात् एकस्मिन्नेव वृत्ते एकस्मिन्नेव व्याससूत्रे उभयप्रान्तयोः यदा रवीन्दु भवतः तदा भवति पूर्णिमान्तकालः। अतः अमावस्यान्ते तुल्ययोः रविचन्द्रयोः एकस्मिन्नेव दृष्टिसूत्रे ऊर्ध्वाधः रूपेण स्थितत्वात् सूर्यग्रहणं जायते। तथा च पौर्णमास्यन्ते सूर्याद्भार्धे स्थितश्चन्द्रः भूभातुल्यः भवति, अतः तदेव चन्द्रग्रहणं भवति। ग्रहणकालिकयोः रविचन्द्रयोः साधनकाले इष्टकालिकौ रविचन्द्रौ पर्वकालिकौ क्रियेते। तत्र यदि पर्वकालतः नाम दर्शान्तकालतः अपि च पूर्णिमान्तकालतः यदि इष्टकालः पश्चात् अधिकः तदा तयोः अन्तरं गतनाड्यः भवन्ति। पर्वकालतः इष्टकालो यदि पूर्वं नाम ऊनः तदा तयोः अन्तरम् ऐश्यपर्वनाड्यः भवन्ति।
एवं प्रकारेण गतैष्य पर्वनाडिर्विज्ञाय तयोः फलेन ऊनयुतौ इष्टकालिकौ सूर्येन्दु समकलौ भवतः। अमान्ते राश्याद्यवयवैः पूर्णिमान्ते च अंशाद्यवयवैः तुल्यौ भवत इति पूर्वमेव मया कथितम्। तत्रैव चन्द्रपातः तात्कालिकः वैपरीत्यफलसंस्कारेण पर्वान्तकालिकः भवेत् इति तु स्पष्टमेव पातस्य विपरीतगत्या। अथ उदाहरणमाध्यमेन एतत् सर्वं मया अत्र प्रस्तूयते। तत्र तावत् यस्मिन् राशौ सूर्यस्तिष्ठति ततः षड् राश्यन्तरे भूभा भ्रमति क्रान्तिवृत्ते एव। इत्यनेन रविकिरणवशात् तत्सम्मुखप्रसरणशीलाः किरणाः स्पर्शरेखाभिः सूचिम् उत्पादयन्ति। तत्तु सदा षड्राश्यन्तर एव भवति रेखाणां सरलमार्गे गमनत्वात्, किरणानामपि सरलमार्गे गमनत्वात्। यथा क्षेत्रेऽस्मिन् सर्वं प्रदर्शितमस्ति यत् र इति रविः, भू इति भूकेन्द्रं, च इति चन्द्रः, स्प च इति स्पार्शिकः चन्द्रः नाम स्पर्शकालिकः चन्द्रः, मौ च इति मौक्षिकः चन्द्रः नाम ग्रहणस्य मौक्षकालिकः चन्द्रः, स्प स्वरविशिष्ट स्प इति स्पर्शरेखे वर्तते, य न इति भूभा स्पर्शरेखे वर्तेते अर्थात् भूभारम्भबिन्दुः तयोः योगः, र सु इति दृष्टिसूत्रमस्ति। अत्र र सु इति दृष्टिसूत्रे रविचन्द्रयोः अन्तरम् अशीत्युत्तर एकशतांशात्मकं नाम षड्राश्यात्मकं भवति। र सु दृष्टिसूत्रे रवि भू चन्द्रबिम्बकेन्द्राणाम् एकसूत्रे एव गतत्वात् तेषामन्तरं षड्राशिमितं सिद्ध्यति। अत्रैव ग्रहणस्य सम्भवो भवतीति। तत्रापि चन्द्रपातस्य स्थितिः तु कियद्भिरंशैः नाम एकादशांशैः यत्र अस्माभिः स्वीकृते न्यूनाधिके सति चन्द्रग्रहणं भवति इति विदुषाम् अभिमतम् अस्ति। अस्मिन् क्षेत्रे तावत् स्प स्वरविशिष्ट स्पतः य न पर्यन्तं रविकिरणाः भूपृष्ठे लगन्ति, ततः य सु न सु पर्यन्तं च भूभास्पर्शरेखे चन्द्रकक्षामतीत्य सु इति बिन्दौ सूचिरूपां भूभाम् उत्पादयन्ति। अतः यथा यथा रवेः भ्रमणं भवति तथा तथा भूभायाः भ्रमणमपि जायते। अस्य का उपपत्तिः तावत् वर्तते तन्मया अत्र उपस्थाप्यते। कस्यापि दीपादेः प्रकाशकपदार्थस्याग्रतः निवेशितं किञ्चिद्वस्तु तद्दीपप्रकाशस्य अवरोधकं भवति इति तु स्पष्टमेव। अर्थात् प्रकाशावरोधकवस्तुनः दीपसम्मुखदिशि प्रकाशः तद् इतरदिशि च अन्धकारः भवति, सा तद्दीपकर्तृकच्छाया भवति। तत्र दीपापेक्षया प्रकाशावरोधकस्य पदार्थस्य महत्त्वे तच्छाया अल्पारम्भा बृहत्प्रसारा अनन्ताश्च भवन्ति। अवरोधकपदार्थस्य च दीपापेक्षया अल्पत्वे तच्छाया अग्रतः सङ्कुचिता सूच्याकारा सीमिता च भवति इति छायाक्षेत्रप्रपञ्चरसिकानाम् अतिरोहितमेव वर्तते। तथैव अत्र अभितः प्रसरणशीलानाम् अर्ककिरणानाम् अग्रतः स्थितं भूबिम्बं तु तत्प्रकाशावरोधकं भवति। तत्र सूर्यापेक्षया भूबिम्बस्य अल्पत्वे तयोः क्रमस्पर्शरेखाणाम् अन्तर्भूता भूच्छाया अग्रतः सङ्कुचिता सूच्याकारत्वं याति। तच्छायया मध्यं नाम केन्द्रं, तस्याः छायायाः केन्द्रं रवि भूबिम्बयोः मध्यसूत्रगतं भवति। अर्थात् चन्द्रकक्षायां तत् पूर्वमेव प्रदर्शितं मया। तत्र रवेः क्रान्तिवृत्ते भ्रमणात् भूकेन्द्रमेव क्रान्तिवृत्तस्य केन्द्रत्वाच्च रवि भूबिम्बयोः मध्यगता क्रान्तिवृत्तस्य व्यासरेखा क्रान्तिवृत्तार्धकर्त्री च, तस्यामेव भूच्छायाकेन्द्रमपि भवति। अतः रविकेन्द्र भूच्छायाकेन्द्रयोः एकस्मिन्नेव व्याससूत्रस्य उभयप्रान्ते स्थितिः, अतः भानुर्भार्धे महिच्छाया इति उपपद्यते सुस्पष्टरूपेण। अथ
ग्रहणे ग्राह्य ग्राहकयोः पूर्वापरान्तरस्य याम्योत्तरान्तरस्य च अभावः प्राक् प्रदर्शितः। तेन चन्द्रग्रहणे चन्द्रेण भूभातुल्येन भवितव्यमेव भूभाचन्द्रयोः पूर्वापरान्तराभावः सम्पद्यते। परञ्च भूभायाः स्थितिः तु क्रान्तिवृत्ते भवति। चन्द्रस्तु स्वविमण्डले क्रान्तिवृत्तात् उत्तरे दक्षिणे वा कदम्बसूत्रे शरान्तरे भ्रमति। अतः भूभाचन्द्रयोः याम्युत्तरान्तराभावार्थं चन्द्रशराभावः तु अनिवार्यत्वेन अपेक्षितः वर्तते। तत्र यदा शरः भूभाचन्द्रबिम्बयोः व्यासार्धस्य ऐक्यतुल्यो भवेत् तदा तयोः स्पर्शमात्रं जायते। तदल्पे शरे सति चन्द्रः भूभायां प्रविशति अर्थात् भूभान्तर्गतो जायते, तदा ग्रहणं सम्भाव्यते चन्द्रग्रहणम्। अतः ग्रहणे भूभाचन्द्रबिम्बयोः व्यासार्धैक्यात् अल्पः शरः अपेक्षते। तत्र क्रान्तिविमण्डलयोः सम्पातः चन्द्रपातो वा राहुः इति परिभाषा वर्तते। पातस्थाने क्रान्तिविमण्डलयोः अन्तराभावात् शराभावः जायते, ततोऽन्यत्र च शरः सम्भवति। चन्द्रग्रहणे सूर्यात् राशिषट्कान्तरे भूभा चन्द्रश्च तुल्यौ, तत्समे चन्द्रपातेऽपि चन्द्रशरस्य तत्र शून्यत्वात् चन्द्रग्रहणं तु अवश्यम्भावि भवति। एवमेव यदा पातः सूर्यतुल्यः तदा पातोनो रविः शून्यसमः भवति। ततश्चन्द्रस्य भार्धे स्थितत्वात् विपातचन्द्रो भार्धसमः। प्रकृतसिद्धान्ते यतः पातश्चक्रशुद्धो अतः विपातग्रह एव शरसाधनोपयुक्तः सपातग्रहो अवगम्यः अस्माभिः। शून्यसमे भार्धसमे च ग्रहे भुजाभावाच्छराभाव उभयत्रापि सिद्धः। तेन सूर्यतुल्येऽपि चन्द्रपाते ग्रहणं तु निश्चितमेव। अथ ग्राह्यग्राहकयोः मानैक्यार्धाल्पे शरमाने ग्रहणं सिद्धम्। अतः तादृशः शरः कदा सम्भवति इत्येतदर्थम् अयम् आयासः वर्तते यत् चन्द्रस्य मध्यमं व्यासार्धं तु भवति षोडशकलाः, भूभायाः मध्यमव्यासार्धं कलात्मकं मानं भवति चत्वारिंशत् कलाः, तयोः द्वयोः व्यासार्धयोः योगः तावद् भवति षट्पञ्चाशत् कलाः। एतत्तुल्ये शरे भुजांशज्ञानार्थम् अस्माभिः प्रयासः क्रियते तावत् चन्द्रविमण्डलयोः परममन्तरं भवति चतुरंशाः त्रिंशत् कलाश्च, अर्थात् कलात्मकमानेन सप्तत्युत्तरद्विशतकलातुल्यं मानं भवति क्रान्तिविमण्डलयोः परमान्तरस्य। तच्च द्वयोः पातात् त्रिभान्तरे भवति। अतः त्रैराशिकानुपातेन यदि परमशरज्यया त्रिज्यातुल्यया भुजज्या तदा मानार्धैक्यतुल्यशरज्यया का इत्यनुपातेन स्पर्शयोग्यविपातार्कभुजज्या तु भवति मानैक्यार्धज्या त्रिज्यया गुणिता परमशरज्यया च भाजिता। तत्र मानोत्थापनेन त्रीणि चत्वारि त्रीणि अष्ट कलाः षट्पञ्चाशत् कलाभिः गुणिता सप्तत्युत्तरद्विशत्कलाभिः भाजिता। अत्र वृत्तस्य षण्णवत्यंशो दण्डवत् परिदृश्यते इति शाकल्यमुनिरुक्तत्वात् स्वल्पान्तरात् ज्या चापयोः अभेदस्वीकरणात् मानं भवति त्रयोदशोत्तरसप्तदशकलातुल्यम्। अस्याः चापं च स्वल्पान्तरात् तावत् द्वादशांशाः स्पर्शयोग्याः विपातार्कभुजांशाः भवन्ति। अतः मानैक्यार्धतुल्यः शरः द्वादशभिः विपातार्कभुजांशैः सिद्धः। तेन द्वादशाल्पे भुजांशे ग्रहणस्य सम्भवः भवति। एतेन कियत् शब्दस्यार्थम् एकादशसङ्ख्याप्युपपद्यते इदानीम्। अथ मानैक्यार्धतुल्ये शरे विपातार्कभुजांशाः द्वादश, ते मध्यमबिम्बवशात् जाता मध्यमाः। तत्र मध्यमस्पष्टार्कयोः अन्तरं परमं मन्दफलं सार्धमंशद्वयं यदि योज्यते तदा परमस्पष्टभुजांशाः सार्धाः चतुर्दश भवन्ति। अतः सपातार्कभुजांशका यदा मनूनकाः स्याद्ग्रहणस्य सम्भवः इति भास्करोक्तमपि उपपद्यते। एतेन यदा भुजांशाः
चतुर्दश अंशतुल्याः तदा ग्रहणस्य संभवः भवति। तथा मध्यमेषु भुजांशेषु अपि द्वादशांशाः परमं मन्दफलं सार्धं अंशद्वयं च विशोध्यते तदा परमाल्पभुजांशाः सार्धनवसमा। अतः नवाल्पे भुजांशे तु ग्रहणम् अवश्यमेव भवति। एवं सर्वग्रहणकाले सम्मीलने वा उन्मीलने भूभा चन्द्रबिम्बकेन्द्रान्तं तयोः मानार्धान्तरतुल्यं चतुर्विंशतिकलामितं भवति। तस्मात् पूर्वोक्तविधिना मध्यमाः भुजांशाः भवन्ति पञ्चांशाः। तेषु परममन्दफलस्य योगे सर्वग्रहणसम्भवे स्पष्टभुजांशाः तु भवन्ति सार्धसप्तासन्नाः। मन्दफलस्य च वियोगे भुजांशाः भवन्ति सार्धमंशद्वयम्। अतः तत्र सर्वग्रहणं तु अवश्यमेव भवतीत्यनुक्तमपि ज्ञेयम्। दर्शः सूर्येन्दुसङ्गमः इत्युक्ते हे अमान्तकाले सूर्येन्दु सर्वावयवेन समौ स्यातामेव। प्रतितिथिं सूर्याचन्द्रमसोरन्तरं तु द्वादशांशाः भवन्ति। अतः पूर्णिमान्ते द्वादशगुणाः पञ्चदश अशीत्युत्तरैकशतांशाः नाम राशिषट्कमन्तरः। पूर्णान्ते तयोरन्तरं भार्धतुल्यम् अंशाद्यवयवः तयोः तुल्य एव भवति। पर्वान्तकालात् इष्टकालस्य आधिक्ये पर्वान्तकालिकग्रहादिष्टकालग्रहो अधिको भवति। अतः तदन्तरोत्थफलेन ऊन इष्टग्रहः पर्वान्तकालग्रहः स्यात्। पर्वान्तकालादिष्टकालस्य अल्पत्वे च पर्वान्तग्रहाद् इष्टग्रहो अल्पः। तेन तदन्तरोत्थफलेन युक्त इष्टग्रहः पर्वान्तकालग्रहो भवेत् इति तु युक्तमेव। अथ पातस्य वामगतित्वात् ऐश्यफलं ऋणफलं गतफलं धनं युक्तियुक्तमेव भवति। अथ ग्राह्यग्राहकयोः निर्णयः कथं कर्तव्यः। तत्र तावत् ग्रहणसम्भावनां विज्ञाय इदानीं ग्रहणकाले ग्राह्यग्राहकयोः निर्णयः अस्माभिः कर्तव्यः। तदर्थं भवद्भिः पूर्वमेव पठितं यत् रविग्रहणे दर्शान्ते सूर्यः सूर्यात् अधो भवति इति कारणेन चन्द्रः सूर्यस्य आच्छादकः। ततश्च बुधशुक्रावपि सूर्यस्य अधोवर्तिनौ भवतः। तर्हि कथं ग्रहणं न जायते? यतो हि तयोः मण्डलाल्पत्वात् आच्छादकत्वं न सम्भाव्यते। तथा च चन्द्रस्य अधोभागे ग्रहकक्षाभावात् षड्भान्तरे भुवः प्रतिबद्धाः रविकिरणाः चन्द्रपृष्ठे नैव पतन्ति इति कारणात् निष्प्रभस्य तावत् चन्द्रस्य भूभायां प्रवेशात् भूभा चन्द्रस्य आच्छादिका भवति। तदेवात्र ग्रन्थेस्मिन् आर्षे सूर्यसिद्धान्ते वर्ण्यते यत् छादको भास्करस्येन्दुरधस्थो घनवद् भवेत् भूच्छायां प्राङ्मुखश्चन्द्रो विशत्यस्य भवेदसौ। अस्य व्याख्या तावत् वर्तते यत् भास्करस्य नाम सूर्यस्य छादकः अर्थात् ग्राहकः चन्द्रः भवति। ननु भास्करस्येन्दुश्छादकः कथम् इत्यताह यतश्चन्द्रो अधः नाम सूर्याद् अधः कक्षास्थः अतः घनवत् यथा सूर्यादधस्थः मेघः सूर्यमाच्छादयति तथैव अधः कक्षास्थः रविमाच्छादयति चन्द्रः। समानराश्यादिकः एवंविधः चन्द्रः सूर्यमाच्छादयति। एतेन यथा मेघच्छन्नो रविः क्वचिच्छन्नः क्वचित् दृश्यः तथैव भिन्नकक्षास्थेन इन्दुना आच्छादितः सूर्यः क्वचिदाच्छादितः क्वचित् दृश्य एव। अतः सूर्यग्रहणं न सार्वभौमम् इति सूचितम्। अर्थात् पृथिव्याः सर्वेषु भागेषु युगपदेव सूर्यग्रहणं न दृश्यते। अतः सूर्यग्रहणे रविः ग्राह्यः चन्द्रश्च ग्राहकः इति सिद्धः। अथ चन्द्रः प्राङ्मुखः नाम स्वगत्या स्वकक्षायामेव पूर्वाभिमुखः गच्छन् स्वकक्षायां भूच्छायां प्रविशति। अतः अस्य चन्द्रस्य असौ भूच्छाया छादिका भवेत्। चन्द्रकक्षातः अधः ग्रहकक्षायाः अभावात् तदधः स्थितया भुव एव चन्द्राद् भार्थस्थितार्ककिरणकर्तृच्छाया
चंद्रप्रकाशावरोधिका भवति इति चंद्रग्रहणे भूभा आच्छादिका चंद्रश्च छाद्यः भवतः। अत्र छाद्यच्छादकयोः एककक्षागतत्वात् चंद्रग्रहणं सार्वत्रिकं दृग्योग्यं च भवति, अर्थात् यत्रापि चंद्रस्य दर्शनं जायते तत्र चंद्रग्रहणस्यापि दर्शनं युगपदेव जायते। यतः पूर्वाभिमुखः गच्छन्निन्दु रविं पिधत्ते, अतः सूर्यग्रहणे तु पश्चिमतः स्पर्शः पूर्वतश्च मोक्षः जायते, तथा च चंद्र एव पूर्वाभिमुखः स्वकीयकक्षायां गच्छन् यदा भूभां प्रविशति, अतः चंद्रग्रहणे पूर्वतः स्पर्शः पश्चिमतश्च मोक्षः इति अवगन्तव्यम् अस्माभिः। अथ अस्य प्रदर्शनं क्षेत्रमाध्यमेन मया इदानीं क्रियते। तत्र रविचंद्रग्रहणयोः संभावना विषयकम् इदं क्षेत्रमत्र द्रष्टव्यम्। अनेन ग्रहणद्वयमपि कथं भवता इति भवन्तः ज्ञातुं प्रभविष्यन्ति। तत्तु यथा क्षेत्रेस्मिन् प्रदर्शितमस्ति यत् वस्तुतः वयं जानीमः यत् चंद्रस्य मध्यमव्यासार्धं भवति षोडशकलाः, भूभा मध्यमव्यासार्धं च भवति चत्वारिंशत् कलाः। एतयोः द्वयोः योगः तावद् भवति षट्पञ्चाशत् कलाः। षट्पञ्चाशत् कलातुल्ये शरे भुजांशज्ञानार्थम् अयम् आयासः अस्माभिः क्रियते तावत् क्रान्तिविमण्डलयोः परमान्तरं भवति सप्तत्युत्तरद्विशत् कलात्मकम्। अतः यदि परमशरज्जया त्रिज्यया त्रिज्यातुल्या भुजज्या लभ्यते तर्हि मानार्धैक्यतुल्यशरज्जया का इत्यनुपातेन स्पर्शयोग्य विपातार्कभुजज्या अस्माभिः लभ्यते त्रयोदशोत्तरसप्तशतकलातुल्या। अस्याः चापं च स्वल्पान्तरा द्वादशांशः, अतः स्पर्शयोग्य विपातार्कभुजांशाः भवन्ति द्वादशांशाः। अत एव मानैक्यार्धतुल्यशरः द्वादशांशः सिद्धः, तेन द्वादशांशन्यूनभुजांशे ग्रहणः ग्रहणं सम्भाव्यते। अनेन कियत् इति शब्दस्यापि एकादशांशन्यूनाधिके शरे ग्रहणं सम्भवतीति सिध्यति। अत्र वस्तुतः सारांशरूपेण वयं वक्तुं शक्नुमः यत् कस्यापि खगोलस्थपदार्थस्य अनेकस्थानात् कृतस्पर्शरेखाभिः स्पृष्टप्रदेशरूपं वृत्तानुकारं भवति, सः गोलात्मकः लक्ष्यते। तथा च अस्माकं दृष्टिस्थानात् कृताभिः क्रमस्पर्शरेखाभिः स्पृष्टं बिम्बपृष्ठप्रदेशात्मकदृश्यवृत्तात् दृष्टिसम्मुखः अर्धाल्पभागः एव दृश्यः भवति, तदितरः यः भागः अवशिष्यते सः भागः अदृश्यः भवति रविकिरणसंयोगाभावात्। तथा च रविबिम्बात् ग्रहबिम्बयोः कृतक्रमस्पर्शरेखाभिः एका सूची जायते, सा तत्र रविबिम्बात् ग्रहबिम्बस्याल्पत्वे ग्रहाभिमुखी भवति, क्रमसङ्कुचिता च भवति, सा एव तद्ग्रहच्छाया इत्यपि कथ्यते। पदार्थोच्छ्रयतो अधिक उच्छ्रये यदि तेजोवान् कश्चिदन्यः पदार्थः तिष्ठति तदा तु छाया परिमिता भवति। बिम्बद्वयकेन्द्रबद्धसूत्रमेव बिम्बान्तरसूत्रमपि उच्यते। तथा च सूर्यसकाशात् सर्वदा षड्भान्तरे एव भूच्छाया भ्रमति। अपि च एकादशांशात् ऊनाधिके भुजांशे चन्द्रपाते ग्रहणं सम्भवति। अमान्तकाले रविचन्द्रयोः राश्याद्यवयवाः समानाः भवन्ति, पूर्णिमान्ते च राश्यात्मकमन्तरं षड्राशिमितम् अंशाद्यवयवाः च तुल्याः एव भवन्ति इत्येवमुक्त्वा विरमामि। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।